ॐ श्रीगुरुभ्यो नमः। శ్రీమద్భగవద్గీత 14వ అధ్యాయం గుణత్రయ విభాగ యోగం 24వ శ్లోకము. సమదుఃఖ సుఖ స్వస్థ సమలోష్టాశ్మకాంచనః తుల్య ప్రియా ప్రియో ధీరస్తుల్య నిందాత్మ సంస్తుతిః. త్రిగుణాతీతుడు ఆత్మభావమునందే నిరంతరము స్థితుడై ఉండును. సుఖదుఖములను సమానముగా భావించును. మట్టి, రాయి, బంగారముల యందు సమభావమునే కలిగి ఉండును. ప్రియాప్రియముల యందు, నిందాస్తుతుల యందు సమభావమునే కలిగి ఉండును. అతడే ధీరుడైన జ్ఞాని. సమదుఃఖ సుఖః समदुःखसुखः స్వస్థః स्वस्थः సమదుఃఖ సుఖ స్వస్థః समदुःखसुखस्वस्थः సమలోష్టాశ్మకాంచనః समलोष्टाश्मकाञ्चनः సమలోష్టాశ్మకాంచనః समलोष्टाश्मकाञ्चनः సమదుఃఖ సుఖ స్వస్థ సమలోష్టాశ్మకాంచనః समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः తుల్య ప్రియా ప్రియో तुल्यप्रिया प्रियो ధీరః धीरः తుల్య ప్రియా ప్రియో ధీరః तुल्यप्रिया प्रियो धीरः తుల్య నిందాత్మ సంస్తుతిః तुल्यनिन्दात्मसंस्तुतिः తుల్య నిందాత్మ సంస్తుతిః तुल्यनिन्दात्मसंस्तुतिः తుల్య ప్రియా ప్రియో ధీరస్తుల్య నిందాత్మ సంస్తుతిః तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः సమదుఃఖ సుఖః समदुःखसुखः స్వస్థః स्वस्थः సమదుఃఖ సుఖ స్వస్థః समदुःखसुखस्वस्थः సమలోష్టాశ్మకాంచనః समलोष्टाश्मकाञ्चनः సమలోష్టాశ్మకాంచనః समलोष्टाश्मकाञ्चनः సమదుఃఖ సుఖ స్వస్థ సమలోష్టాశ్మకాంచనః समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः తుల్య ప్రియా ప్రియో तुल्यप्रिया प्रियो ధీరః धीरः తుల్య ప్రియా ప్రియో ధీరః तुल्यप्रिया प्रियो धीरः తుల్య నిందాత్మ సంస్తుతిః तुल्यनिन्दात्मसंस्तुतिः తుల్య నిందాత్మ సంస్తుతిః तुल्यनिन्दात्मसंस्तुतिः తుల్య ప్రియా ప్రియో ధీరస్తుల్య నిందాత్మ సంస్తుతిః तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः సమదుఃఖ సుఖ స్వస్థః समदुःखसुखस्वस्थः సమలోష్టాశ్మకాంచనః समलोष्टाश्मकाञ्चनः తుల్య ప్రియా ప్రియో ధీరః तुल्यप्रिया प्रियो धीरः తుల్య నిందాత్మ సంస్తుతిః। तुल्यनिन्दात्मसंस्तुतिः। समदुःखसुखस्वस्थः। समदुःखसुखस्वस्थः। समलोष्टाश्मकाञ्चनः। समलोष्टाश्मकाञ्चनः। तुल्यप्रिया प्रियो धीरः। तुल्यप्रिया प्रियो धीरः। तुल्यनिन्दात्मसंस्तुतिः। तुल्यनिन्दात्मसंस्तुतिः। समदुःखसुखस्वस्थः। समलोष्टाश्मकाञ्चनः। समदुःखसुखस्वस्थः। समलोष्टाश्मकाञ्चनः। तुल्यप्रिया प्रियो धीरः। तुल्यनिन्दात्मसंस्तुतिः। तुल्यप्रिया प्रियो धीरः। तुल्यनिन्दात्मसंस्तुतिः। समदुःखसुखस्वस्थः। समलोष्टाश्मकाञ्चनः। समदुःखसुखस्वस्थः। समलोष्टाश्मकाञ्चनः। तुल्यप्रिया प्रियो धीरः। तुल्यनिन्दात्मसंस्तुतिः। तुल्यप्रिया प्रियो धीरः। तुल्यनिन्दात्मसंस्तुतिः। समदुःखसुखस्वस्थः। समलोष्टाश्मकाञ्चनः। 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 समदुःखसुखस्वस्थः। समलोष्टाश्मकाञ्चनः। तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः। तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः। समदुःखसुखस्वस्थः। समलोष्टाश्मकाञ्चनः। समदुःखसुखस्वस्थः। समलोष्टाश्मकाञ्चनः। तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः। तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः। समदुःखसुखस्वस्थः। समलोष्टाश्मकाञ्चनः। समदुःखसुखस्वस्थः। समलोष्टाश्मकाञ्चनः। तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः। तुल्यप्रियाप्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः। समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः। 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 तुल्यप्रियाप्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः। सर्वं श्रीकृष्णार्पणमस्तु।